ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। स्थितां सुवर्णैर्वयति स्म तद्गुणैः। सितांशुवर्णैर्वयति स्म तद्गुणैः सितांशुवर्णैर्वयति स्म तद्गुणैः महाशिवें नः सह कृत्वरीबहुम्। महाशिवेन्वेम्नः सह समकृत्वरि सह कृत्वरीबहुम्। महाशिवेन् शिवेम्नः सहकृत्वरि बहुम् दिगङ्गनाङ्गावरणं रणाङ्गने। दिगङ्गणा दिगङ्गणां दिगङ्गनाङ्गा नाङ्गावरणम् दिगङ्गन अङ्ग आवरणम्। दिगङ्गनाङ्गावरणं रणाङ्गणे दिगङ्गनाङ्गावरणं रणाङ्गणे यशः पटं तद्भट चातुरीतुरी। यशः पटं तद्भटचातुरी यशः पटं तद्भटचातुरी तुरी सितांशुवर्णैः वयति स्म तद्गुणैः महा शिवेम्नः महाशिवेम्नः इति महाशिवेम्नः सहकृत् सहकृत्वरी। सहकृत्वरे बहुं दिगङ् दिगङ्ग दिगङ्गना अङ्गावरणं दिगङ्गनाङ्गावरणम् इति एकः एव शब्दः। दिगङ्गनाङ्गावरणं हम्म, रणाङ्गने रणाङ्गणे हम्म, यशः पटं हम्म। तद्भटचातुरीतुरी तद्भट चातुरी तुरी। वयति स्म। वयति स्म वयति वयति नाम ज्ञायते वा? न वयनं नाम वस्तुतः एकं भवति। किम् उच्यते? निट्टिङ्ग्। ఉమ్, నిట్టింగ్ నిట్టింగ్ అంటే కుట్టడం కుట్టడం. ఆ, ఆ, నేయడం అని అంటారు తెలుగులో. ఆ, బట్టలు నేయడం नाम पट वस्त्राणां वयनं भवति। वयनेन वस्- वस्त्राणि उत्पद्यन्ते। सीव्यति अपि सीव्यति इति स्टिचिङ्ग्। समानार्थమే स्टिचिङ्ग् इस् डिफरेण्ट् फ्रम् इदं किमुच्यते? यान् वुलन् ఆ, निट्टिङ्ग्। निट्टिङ्ग् नाम येन वस्त्रस्य निर्माणं भवति। द्वयोः वस्त्रयोः यदि एकीकरणं तदा सीवनं क्रियते। So ఉమ్, that is stitching. Stitching is different from weaving. ఉమ్, Weaving. అవగతం वयनं అవగతం नाम weaving. ఉమ్, अवगतम्? అవగతం And in another sense, it is like you are expanding, you are creating something, right? ఉమ్, तथापि अर्थः भवति। वयति स्म। वयति स्म का कः वयति? आ, वयति स्म। सहकृत्वरी इति वा तद्भट चातुरीतुरी। तद्भटचातुरीतुरी अस्तु तद्भट चातुरीतुरी कथं भूता? आ, सहकृत्वरी। सहकृत्वरी कस्य सहकृत्वरी? आ, महाशिव हा, शिवेम्ना महाशिवेम्नः सहकृत्वरी तद्भट चातुरीतुरी वयति स्म। कं वयति वयति स्म? स्म एतत् यशः दिगाङ्गनाङ्गावरणम् पटम्। यशः तद्विशेषणं। पटम् यशः पटम् कथं भूतं? बहुं यशः पटम्।
हम्म। पुनः कथं भूतं दिगंगनांगा। दिगङ्गनाङ्गाभरणम् दिगंगनांगा। दिगङ्गनाङ्गाभरणं बहुं यशः पटं वयति स्म कैः वयति स्म अ, त तद्गुणैः तद्गुणैः सितांशुवर्णैः तद्गुणैः। शितांशुवर्णैः तद्गुणैः वयति स्म कस्मिन् रणाङ्गने रणांगणे। तर्हि महाशिवेम्नः सहकृत्वरी तद्भटचातुरी तुरी रणाङ्गने सितांशुवर्णैः तद्गुणैः दिगाङ्गनाङ्गाभरणं बहुं यशःपटं वयति स्म महाशिवेम्नः सहकृत्वरी सह तद्भटचातुरी तुरी तद्भटचातुरीतुरी दिगाङ्ग न न न अत्र सितांशुवर्णैः रणाङ्गने तद्गुणैः। आ, रणाङ्गने रणाङ्गने रणाङ्गणे हम्म, सितांशुवर्णैः तद्गुणैः हम्म, दिगाङ्गनाङ्गावरणं हम्म, अ, बहुं यशःपटं हम्म, वयति स्म। हम्म। तर्हि अर्थस्य ज्ञानार्थं किमपेक्षते इत्युक्ते आदौ वस्त्रस्य निर्माणं कथं भवति इति ज्ञातव्यम् हम्म। वस्त्रस्य निर्माणं कथं भवति कदाचित् दृष्टं वा न न दृष्टम् వేసుకోవడం వరకే. హ్యాండ్లూమ్ మిషన్ कथं भवति इत्युक्तौ देर् विल् बि अ फ्रेम् एवं रूपेण आदौ किं तत्र तन्तवः भवन्ति थ्रेड्स् विल् बि फस्ट् पुट् इन् हारिजाण्टल् ओके तद्दृष्टा आमाम्। अनन्तरं किं भवति तत्र एकं इदं भवति अ, काष्ठेनैव एकं निर्मितं भवति तस्य अन्तः वस्त्रं भवति थ्रेड् सर्वं इदं कृतं भवति तद् किं भवति इत्युक्तौ वर्टिकल् तद् दीयते वर्टिकल् वा न न एवं रूपेण नाम एवं हारिजाण्टल्। तु वन् वे दिस् एवमपि भवति सो प्लस् भवेत् खलु तदानीमेव वयनं भवति अन्यथा तन्तवः एव तिष्ठन्ति तर्हि अस्मिन् पार्श्वे यत् काष्ठद्वयम् अपेक्षते सो यु नीड् अ फ्रेम् तस्य काष्ठस्य वयदण्डः इति संज्ञा तुरी वेमादिकं पटस्य वेम इति उच्यते वेम इति वा उच्यते वयदण्डः इति वा उच्यते तुरी इति भवति यद् मध्ये निक्षिप्य यत् वस्त्रस्य यत् भवति खलु तत् तुरी इति तस्य संज्ञा तर्हि एकस्य वस्त्रस्य वयनार्थम् इदं द्वयं मुख्यं तुरी एवं वेम इति द्वयमपि अपेक्षते इदानीम् अत्र अनेन किं भवति वस्त्रं निर्मितं भवति वस्त्रेण किं क्रियते इत्युक्तौ आच्छादनं खलु क्रियते आम्। तर्हि तदपि एकम् आभरणं स्त्रीणां तदेकम् आभरणम् इदानीं वस्त्रं प्रकृते श्वेतवर्णे अस्ति श्वेतवर्णं श्वेतवर्णे अस्ति इति चिन्तयतु अनन्तरम् अत्र कस्य आवरणं क्रियते इत्युक्तौ दिगेव अङ्गनाः दिशः एव अङ्गनाः तेषाम् आवरणार्थं वस्त्रं वयति नलः नाम अहं केवलम् आदौ अर्थं वदामि तदुत्तरं प्रतिपदार्थं जानीमः इदानीं दिशः एव अङ्गनाः नाम स्त्रियः तेषाम् आभरणरूपं वस्त्रम् अयं नलः वयति नाम अयं नलः वयति केन वयति इत्युक्तौ श्वेतवर्णतन्तुभिः वयति अत्र वेम अपेक्षते एवं तुरी अपेक्षते वयनार्थं तर्हि तत्र वेम किं भवति इत्युक्तौ तस्य खड्गः तुरी भवति तस्य भटाः अथवा सः एव भटः वा सः एव तुरी अथवा तस्य सेना वा तुरी तस्य खड्गः भवति वयः वेम अनेन सह वस्त्रं श्वेतवर्णवस्त्रं नाम कीर्तिरूपं तस्य कीर्तिः श्वेतवर्णेन उच्यते अत्र
कीर्त्यात्मक श्वेतवर्ण वर्णविशिष्टवस्त्रेण सः दिशरूप अङ्गनाः सः आच्छादयति। नाम तस्य कीर्तिः सर्वत्र व्याप्ता, सर्वासु दिक्षु तस्य कीर्तिः व्याप्ता। तस्य कारणं किम् इत्युक्तौ तस्य सहकार्यकारणं भवति तस्य सेना एवं तस्य खड्गश्च इति। अवगतम्? अरे अवगतम्। इदमत्र उच्यते। तर्हि अनेन अभिप्रायः कः इत्युक्तौ सर्वासु दिक्षु तस्य कीर्तिः प्रसृता, तदपि तस्य शौर्यवशात् तस्य कीर्तिः प्रसृता इति। तदुच्यते। तर्हि महासि वेम्नः। असिः नाम किम्? असिः नाम खड्गः। महासिः तस्य बृहत्, तस्य बृहद्यः खड्गः अस्ति तदेव वेम। तादृश वेम विशिष्टः सः। सः नाम उच्यते तस्य नलस्य सहकृत्वरी नाम सहकारिकारणं भवति तद्भटचातुरीतुरी। तस्य ये भटाः नाम नलस्य ये भटाः तेषां यत् चातुर्यं नाम नैपुण्यं नाम युद्धे युद्धकौशलं यदस्ति तदेव तुरी अस्ति। तर्हि इदानीं तस्य खड्गः एव वयोदण्डः, वेमदण्डः, वायदण्डः। तस्य सेनायाः यत् युद्धकौशलमस्ति तदेव तुरी। तत् सहकारणीभूता सा तुरी। सा तुरी किं करोति इत्युक्तौ रणाङ्गणे, नाम रणः एव अङ्गनम्। अङ्गनं नाम किं? क्षेत्रम्। नाम इदानीं अस्त्रस्य वयनार्थमपि किञ्चित् क्षेत्रम् अपेक्षते खलु? आम्। तद्वत् अस्य कीर्तिवस्त्रस्य वयनार्थं क्षेत्रं किम् इत्युक्तौ रणाङ्गणम्। नाम रणप्रदेशे सितांशुवर्णैः, सितांशुः नाम किं? शुभ्रैः इत्यर्थः। सितांशुः वस्तुगत्या सितांशुः नाम चन्द्रः। नाम श्वेत कान्तिविशिष्ट वर्णैः वर्णैः नाम श्वेतवर्णेन तत्र विद्यमानैः तद्गुणैः तस्य नलस्य ये गुणाः, शौर्यादिरूपाः गुणाः। गुणशब्दस्य इदमप्यस्ति तन्तुः इत्यप्यर्थः। गुणः नाम तन्तुरपि। तन्तुः ज्ञायते खलु? तन्तुः तैः तन्तुभिश्च अथवा तस्य गुणैः दिगङ्गनाङ्गाभरणं। दिशः एव अङ्गनाः नाम स्त्रियः। तेषाम् अङ्गनानां यद् अङ्गस्य आभरणम्, अङ्गानां नाम तेषां स्त्रीणाम् अङ्गानाम् अवयवानां यद् आभरणभूतम् इदं नाम आच्छादनभूतम् इदम्, आभरणेन आच्छादभूतम् इदं बहुं नाम बृहत्, बहु विस्तृतं। यशः पटं, यशः एव सः पटः, पटः नाम वस्त्रं। यशः पटं वयति स्म। किं वयति स्म? तस्य भटचातुरी कीर्तिः। ओ यदस्ति, युद्धकौशल्यं यदस्ति सहकार्यकारणभूतं, तत् इदं वस्त्रं यशः पटं वयति स्म। अवगतं वा? अत्र रूपकम्। आमां किन्तु अत्र दिगाङ्गना इति इत्युक्ते तत्र दिक् एव अङ्गना इति वा अर्थः? नाम इदानीं राज्यलक्ष्मीः इत्युच्यते खलु? भूमिः स्त्रीत्वेन परिगण्यते खलु? आम्। तर्हि इदानीं दिशः अपि स्त्रीरूपः। तर्हि अवगतम्। सर्वत्र विद्यमानस्त्रीरूपदिशां यत् तेषाम् अवयवानाम् आभरणभूतः भवति अयं पटः। तादृशं पटं वयति। अवगतम्। अवगतम्। अवगतम्? हम्म। अस्तु, अवगतम्। अत्र यशः पटम् इति भवति खलु? यशः पटं वयति सः। किं किम्? न सः न एतत् इत्युक्ते किञ्चित् सुलभतया वक्तव्यं चेत् हम्म, तस्य सेना हम्म, तस्य कीर्तिः प्रसारयति तदेव खलु? हम्म। अस्तु, अस्तु। बहु तावदेव वक्तव्यम्। क्लिष्टेन वक्तम्। एवं तस्य सेना एवं तस्य गुणैश्च तस्य कीर्तिः प्रसृता भवति, सेनया गुणैश्च। हम्म। सहकृत्वरी इत्युक्ते तदेव वा? सहकारिणी, सहकारणम्।
सः कारणः सः भूतः। कारणम्। अस्तु। अत्र प्रथममस्ति सितांशु वर्णैः। सितांशुवर्णैः। सितांशुः इत्युक्ते श्वेतमेव खलु। हा। सितांशुः वर्णः ये येषां ते हम्म, ये अत्र किं सितांशुवर्णैः गुणः येषां ते हम्म, सितांशुवर्णाः हम्म। तैः तैः सितांशु। सितांशुवर्णैः। तस्य आ, गुणाः तद्गुणाः तैः तद्गुणैः महासि वेम्नः। आ, आ, अस् महाञ्चासौ असिः महासिः महाञ्चासो महाशवेव वेमा महासि वेमा तस्य महासि वेम्नः। महाञ्चास महा महा हम्म, महाञ्चासो असि असिश्च। असिः हम्म, असिः असिश्च महासि हम्म। आम्, महासि महासिः एव वेम वेमा महासि महासि वेमा। वेमा तस्य महासि वेम्नः। हम्म। सः घट कृत्वरि अपि सः कृत्वरि इति तथा अ, अ, इदमेव कृदन्तमेव रूपम् अतः अत्र समासः किमपि नास्ति। अस्तु। तद्भटचातुरी। एतदपि अस्ति खलु दिगाङ्गनाङ्गावरणम्। हम्म। आ दिशः दिक् एव अङ्गनाः दिगङ्गनाः दिगङ्गनानाम् अङ्गानि दिगङ्गनाङ्गानि कानि तेषाम् आवरणम्। वरणं तेषाम् आवरणम्। अ, रणस्य अङ्गणम् रणाङ्गणम्। रणा रणानाम् अङ्गनं रणस्य रणस्य अङ्गनं अङ्गणम् रणाङ्गनं रणाङ्गणम्। रणाङ्गनं तस्य भटः यशसः पटः। यशसः पटः हम्म। इत्युक्ते तद्भटः इत्यस्य तद्भटः तस् तस्य भटः तद्भटः अथवा तस्य तस्य भटाः भटः तद्भटाः तद्भटानां चातुरी तद्भटचातुरी तद्भटचातुरी एव तुरी तद्भटचातुरी तुरी। तुरि अ, तस्य भटः तद्भटः हम्म, नो चेत् तद्भटाः हम्म, तद्भटानां चातुरी हम्म, तद्भट तद् भटचातुरी हम्म, भटचातुरी एव तुरी तद्भटचातुरी तुरी। हम्म। अस्तु। यशः एव पटः यशः पटः। यशः एव पटः यशः पटः अस्तु। यशसः पटः इति न भवति यतः अत्र रूपकं खलु उच्यते। आम्। अत्र पटम् इत्युक्ते पटः तत्र नाम वस्त्रम्। क्षेत्रं वस्त्रम् वस्त्रम् अस्तु अस्तु। एकवारं सितांशुवर्णैर्वयति स्म तद्गुणैः। तद्गुणैः महाशिवेम्नः सह कृत्वरी बहुं दिगाङ्गनाङ्गावरणं वरणं रणाङ्गणे यशः पटं तद् यशः पटं तद्भट चातुरी तुरी।